ओम नमो नारायणाय नमः। आज आप दिव्य नारायण सूक्त श्रवण करने वाले हैं, जो कि हमने पूर्ण 11 बार श्रवण कराने के लिए उपलब्ध कराया है। भगवान विष्णु श्री हरि नारायण की कृपा प्राप्त करने के लिए यह सूक्त विशेष माना जाता है। जो व्यक्ति इस सूक्त को श्रवण करता है या पाठ करता है, उसके जीवन से समस्त प्रकार के संकट, विघ्न, विपत्ति दूर हो जाते हैं। पितृबाधाएं शांत हो जाती हैं, ग्रह बाधाओं से मुक्ति मिल जाती है, घर से दारिद्रता दूर हो जाती है, मन को अति शांति प्राप्त होती है। कहा जाए कि समस्त प्रकार के रोग दोष और समस्त प्रकार की बाधाएं दूर हो जाती हैं। चलिए श्रवण करते हैं भगवान श्री हरि विष्णु नारायण का नारायण सूक्त और भगवान विष्णु की कृपा प्राप्त करते हैं। नारायण सूक्तम ओम सहस्रशीर्षदेवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण गुंहरिं विश्वमेवेदं पुरुषः सद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वत गुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते पिवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कवि गुं समुद्रेऽन्तं विश्वशंभुवं पद्मकोश प्रतीकास हृदयं चाप्यधोमुखम् अद्यो निष्ठया भितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवि तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकवत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायण सूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण गुंहरिं विश्वमेवेदं पुरुषः सद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वत गुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं
दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वसम्भुवं पद्मकोश प्रतीकासं हृदयं चाप्यधोमुखम् अद्यो निष्ठया भितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवितिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकबत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायण सूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वसम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वसम्भुवं पद्मकोश प्रतीकासं हृदयं चाप्यधोमुखम् अद्यो निष्ठया भितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवितिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकबत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्
प्रचोदयात् इति नारायणसूक्तम्। ॐ नमो नारायणाय, ॐ नमो नारायणाय, ॐ नमो नारायणाय। नारायणसूक्तम्। ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कवि गुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया भितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवि तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकबत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम्। ॐ नमो नारायणाय, ॐ नमो नारायणाय, ॐ नमो नारायणाय। नारायणसूक्तम्। ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कवि गुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया भितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्य
विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्या कोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवितिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकवत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायण सूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोश प्रतीकासं हृदयं चाप्यधोमुखम् अद्यो निष्ठया भितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्या कोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवितिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकवत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ
नमो नारायणाय नारायण सूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण गुंहरिं विश्वमेवेदं पुरुषः सद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वत गुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते पिवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कवि गुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया भितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवि तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकबत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायण सूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण गुंहरिं विश्वमेवेदं पुरुषः सद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वत गुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते पिवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कवि गुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया भितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्
नाहारमजरः कवि तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकवत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायण सूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषः सद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कवि गुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोश प्रतीकास हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवि तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकवत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायण सूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषः सद्विश्वमुपजीवति पतिं विश्वस्यात्मे
शाश्वतात्मेश्वर गुं शाश्वत गुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कवि गुं समुद्रेऽन्तं विश्वसम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठयाभितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवि तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकबत्तन्वीता भास्वत्तनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायण सूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वसम्भुवं विश्वं नारायणं देव अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण गुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर गुं शाश्वत गुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कवि गुं समुद्रेऽन्तं विश्वसम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठयाभितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महासन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशीरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठन्नाहारमजरः कवि तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे भास्वरा नीवारसूकबत्तन्वीता भास्वत्
तणूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः स हरिः सेन्द्र परमस्वराट् ऋतुगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय।